सूनु वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनु वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः
वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः
उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च
सूनु वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः
लक्ष्मणश्चैव सीता शोकविनाशकः लक्ष्मण प्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता
दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबल रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः
सूनु वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जने सूनुः वायुपुत्रो महाबलः रामेष्ट फल्गुनसखा पिङ्गाक्षो अमितविक्रमः
उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता
फल्गुनसखा पिङ्गाक्षो अमितविक्रम उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनीसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः
उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनो वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनेसुनुः वायुपुत्रो महाबलः रामेष्टफल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च
पञ्चदशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबल रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनु वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनु वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य दर्पः हनुमानञ्जनी सुनुः वायुपुत्रो महाबलः रामेष्टः फल्गुनसखा पिङ्गाक्षो अमितविक्रमः उदधिक्रमणश्चैव सीताशोकविनाशकः लक्ष्मणप्राणदाता च दशग्रीवस्य